दशकम् 88 सन्तानगोपालम् प्रागेवाचार्यपुत्रा हृदि निशमनया स्वीयषट्सूनुवीक्षाम् कांक्षन्त्या मातुरुक्त्या सुदलभुवि बलिं प्राप्य तेनार्पितां स्त्वं धातुशाबाधिरण्यान्वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथा पूर्वपुत्रान् मरीचेः श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापित तापसैः समेतः गच्छन् द्विमूर्तिर्भयोर्युगपन्निकेतमेकेन भूरि विभवैर्विहितोपचारः अन्येन तद्दिनभृतैश्च फलौदनाद्यैस्तुल्यं प्रसेदिथ ददाथ च मुक्तिमाभ्याम् भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वम् को वा दैवं निरुन्ध्यादिति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेदं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमदमवदत् प्रेक्षणेनेदि मन्ये नष्टाष्टास्य पुत्रा पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानामथ तदवसरे द्वारकामारपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुदमृतौ विप्रवर्य प्ररोदम् श्रुत्वा चक्रे प्रतिज्ञामनुपहृतसुतः सन्निवेक्ष्ये कृशानुम् मानी सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानसूदिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तथान्या सुरवरनगरीर्विद्यया साद्य सद्यो मोक्षाद्योगपदिष्यन् हुदभुजि भवदा सस्मितं वारिदोऽभूत् सार्थं तेन प्रतीचीं दिशमधिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतस्तिमिरपरमथो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वाराम् पारे त्वं प्राददर्श किमपि हि तमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैरावीतं पीतचेलं प्रदिनवजलदश्यामलं श्रीमदङ्गम् मूर्तीनामीशितारं परमिह तिसृणामेकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो निमितक्षेमरूपम् सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द युवा मामेव द्वावधिगविवृदान्तर्हृदितदया विभिन्नौ सन्द्रष्टुं स्वयमहमहार्षं द्विजसुतान् न एदं द्रागेदानिधि खलु विदीर्णान् पुनरमून् द्विजायादायादा प्रणुदमहिमा पाण्डुजनुषा एवं नानाविहारैर्जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् नीजानो यज्ञभेदैरतुलविहृदिभिः प्रीणयन्नेण नेत्राः भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णः
पूर्णं ब्रह्मैव साक्षाद्यदुषु मनुजदारुषिदस्त्वं व्यलासीः प्रायेण द्वारवत्याममृतदत्तैतदा नारदस्त्वद्रसार्द्रस्तस्मालेभे कदाचित् खलु सुहृदनिधिस्त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मदिमानुथवस्त्वत्तयेव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुरागप्रभृतिभिरतुलैरश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताममृतपदमघु सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूयाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द